ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच अथ तत्रागमद्ब्रह्मा भवान्या च समं भवः महेन्द्रप्रमुखा देवा मुनयः सप्रजेश्वराः पितरः सिद्धगन्धर्वा विद्याधरमहोरगाः चारणायक्षरक्षांसि किन्नराप्सरसोद्विजाः द्रष्टुकामा भगवतो निर्याणं परमोत्सुकाः गायन्तश्च गृणन्तश्च शौरेः कर्माणि जन्म च ववृषुः पुष्पवर्षाणि विमानावलिभिर्नभः कुर्वन्तः सङ्कुलं राजन् भक्त्या परमया युताः भगवान् पितामहं वीक्ष्य विभूतिरात्मनो विभुः संयोज्यात्मनि चात्मानं पद्मनेत्रे न्यमीलयत् लोकाभिरामां स्वतनुं धारणाध्यानमङ्गलम् योगधारणयाज्ञेय्या दग्ध्वा धामा विशत्स्वकम् दिवि दुन्दुभयोनेदुः पेतुः सुमनसश्चखात् सत्यं धर्मो धृतिर्भूमेः कीर्तिश्रीश्चानुतञ्ययुः देवादयो ब्रह्ममुख्यानविशन्तं स्वधामनि अविज्ञातगतिं कृष्णं ददृशुश्चातिविस्मिताः सौदामन्या यथाकाशे यान्त्याहित्वा भ्रमण्डलम् गतिर्न लक्ष्यते मर्त्यैस्तथा कृष्णस्य दैवतैः ब्रह्मरुद्रादयस्ते तु दृष्ट्वा योगगतिं हरेः विस्मितास्तां प्रशंसन्तः स्वं स्वं लोकं ययुस्तदा राजन् परस्य तनुभृज्जननाप्यजेहा मायाविडम्बनमवेहि यथा नटस्य सृष्ट्वात्मनेदमनुविश्य विहृत्य चान्ते संहृत्य चात्ममहिमोपरतः स आस्ते मर्त्येन यो गुरुसुतं यमलोकनीतं त्वाञ्चानयच्छरणदः परमास्त्रदग्धम् जिज्ञेन्तकान्तकमपीशमसावनीशः किं स्वावनेश्वरनजन् मृगजुं सदेहम् तथाप्यशेषस्थितिसम्भवाप्यजेष्वनन्यहेतुर्यदशेषशक्तिधृक् नैच्छत्प्रणेतुं वपुरत्र शेषितं मर्त्येन किं स्वस्थगतिं प्रदर्शयन् य एतां प्रातरुत्थाय कृष्णस्य पदवीं पराम् प्रयतः कीर्तयेद्भक्त्या तामेवाप्नोत्यनुत्तमाम् दारुको द्वारकामेत्य वसुदेवोऽग्रसेनयोः पतित्वा चरणावस्त्रैर्न्यषिञ्चत्कृष्णविच्युतः कथयामास निधनं वृष्णीनां कृत्स्नशो नृप तच्छ्रुत्वोद्विग्नहृदया जनाः शोकविमूर्च्छिताः तत्र स्मत्वरिता जग्मुः कृष्णविश्लेषविह्वलाः व्यसवश्चेरते यत्र ज्ञातयो घ्नन्त आननम् देवकी रोहिणी चैव वसुदेवस्तथा सुतौ कृष्णरामावपश्यन्तः शोकार्ता विजहुः स्मृतिम् प्राणांश्च विजहुस्तत्र भगवद्विरहातुराः उपगुह्यपतींस्तातचितामारुरुः स्त्रियः रामपत्न्यश्च तद्देहमुपगुह्याग्निमाविशन् वसुदेवपत्न्यस्तद्गात्रं प्रद्युम्नादेन् हरे स्नुषाः कृष्णपत्न्यो विशन्नग्निं रुक्मिण्याद्यास्तदात्मिकाः अर्जुनः प्रेयसः सख्युः कृष्णस्य विरहातुरः आत्मानं सान्त्वयामास कृष्णगीतैः सदुक्तिभिः बन्धूनान्नष्टगोत्राणामर्जुनः साम्परायिकम् हतानां कारयामास यथावदनुपूर्वशः द्वारकां हरिणा त्यक्तां समुद्रोप्लावयत्क्षणात् वर्जयित्वा महाराजः श्रीमद्भगवदालयम् नित्यं सन्निहितस्तत्र भगवान् मधुसूदनः स्मृत्याशेषाशुभहरं सर्वमङ्गलमङ्गलं स्त्रीबालवृद्धानादाय हतशेषान् धनञ्जयः इन्द्रप्रस्थं समावेश्य वज्रं तत्राभ्यषेचयत्
श्रुत्वा सुहृद्वधं राजन्नर्जुनात्ते पितामहाः त्वान्तु वंशधरं कृत्वा जग्मुः सर्वे महापथम् य एतद्देवदेवस्य विष्णोः कर्माणि जन्म च कीर्तयेच्छ्रद्धया सर्वपापैः प्रमुच्यते इत्थं हरेर्भगवतो रुचिरावतारवीर्याणि बालचरितानि च शन्तमानि अन्यत्र चेह च श्रुतानि गृह्णन्मनुष्यो भक्तिं परां परमहंसगतो लभेत इति श्रीमद्भागवते महापुराणे वैयासक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायाम् 11 स्कन्धे 31 सर्वत्र गोविन्दनाम संकीर्तनम् गोविन्द गोविन्द।